ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभृजयतेतरां पूर्वार्धे कथिता स्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अधिकथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 38 पाठः गतपाठः प्रवृत्तः। अस्मिन् 38 पाठे तत्र वयं कृञ्चानुप्रयुज्यते लिटि इति सूत्रगतं विशिष्टं सिद्धान्तम् आदाय चर्चां कृतवन्तः। तत्र कृञ्चानुप्रयुज्यते लिटि इत्यस्य विगतपाठे अर्थः दृष्टः। आमन्ताल् लिट्पराः कृभ्वस्तयः अनुप्रयुज्यन्ते इति। तदनन्तरं गतपाठे अस्माभिः ज्ञातं यत् आमन्ताः लिट्पराः कृभ्वस्तयः इति अयम् अर्थः, नाम सूत्रस्य अयम् अर्थः कुतः लभ्यते इति चेत् तत्र प्रत्याहारः आश्रीयते। प्रत्याहारस्य च नाम भवति कृञ्। अत्र प्रत्याहारः वर्तते तेन, नाम कृञ् इति धातौ कृञ् इत्यनेन एकः कृञ् इत्येव न विवक्षितः वर्तते, परन्तु अन्येपि केचन धातवः अथवा कौचन धातू अत्र विवक्षिते स्तः इति आम् प्रत्ययपदक्रियोनुप्रयोगस्य इत्यत्र क्रियङ्ग्रहणं लिङ्गं भवति, ज्ञापकं भवति। कुतः? यतोहि यदि एकस्य एव अनुप्रयोगः क्रियधातोः अभविष्यत् तर्हि तत्र आम् प्रत्ययपदक्रियोनुप्रयोगस्य इत्यत्र क्रियः इत्यस्य ग्रहणस्य अपेक्षैव न भवति स्म। यतोहि आमन्तात् क्रियः एव अनुप्रयोगः भवति इत्ययं विषयः स्फुटः भवति स्म, स्पष्टतया ज्ञायते स्म। एवं किल? अतः तत्र नाम उक्तं यत् इति सूत्रे क्रियग्रहणसामर्थ्यात् अनुप्रयोगः अन्यस्याप्यस्ति इति ज्ञायते। तेन कृभ्वस्ति योगे इत्यतः क्रियो तृतीयशम्भबीजात् कृशौ इति ज्ञकारेण प्रत्याहाराश्रयणात् कृभ्वस्ति लाभः इति तत्र पठितम्। एवं खलु? कृभुः अस् इति एतेषां लाभः नाम प्राप्तिः भवति। स च प्रत्याहारः तद्धितेषु निर्मीयते इति अस्माभिः तत्र पठितम्। ततश्च यद्यपि तस्मिन् प्रत्याहारे आहत्य 4 धातवः वर्तन्ते, परन्तु अनुप्रयोगाय 4 धातून् वयं न स्वीकुर्मः। 3 एव धातून् कृ भू अस् इत्येतां वयं स्वीकुर्मः। तत्र सम्पद् अभिहितौ सम्पदा च इत्यत्र सम्पद्धातुः यः पठितः स तु धातुः तत्र नैव स्वीक्रियते इति। कुतो न स्वीक्रियते इति चेत् तत्र कारणम् उक्तं। नाम तेषां नाम कृभु अस् इत्येतेषां क्रियासामान्यवाचित्वात् आम् प्रकृतीनां विशेषवाचित्वात् तदर्थयोः अभेदेन अन्वयः इति। तदर्थयोः अभेदेन प्रकृते अन्वयः नाम सम्बन्धो भवति इति भावः। सम्पदिस्तु प्रत्याहारे अन्तर्भूतोऽपि अनन्वितार्थत्वात् न प्रयुज्यते। सम्पद्धातुः यः वर्तते सः तु प्रत्याहारे अन्तर्भूतः अस्ति चेदपि तस्य अनन्वितार्थत्वं वर्तते, नाम अभेदेन अन्वयः न भवति।
भेदेन अन्वयः भवति। एवं खलु। तच्च अस्माभिः तत्र ज्ञातं, नाम कृ भू अस् इमाः तिस्रः क्रियाः सामान्यक्रियाः वर्तन्ते। एध, क्रीड, खाद, भुज इमाश्च क्रियाः विशिष्टाः क्रियाः वर्तन्ते। एवं खलु। सामान्यविशेषयोः अभेदेन अन्वयः भवति। विशेषविशेषयोः अथवा विशेषयोः मिथः अभेदेन अन्वयः न भवति, तत्र भेदः एव भवति। सम्पद्धातोः अर्थः विशिष्टः, एधधातोरपि अर्थः विशिष्टः, द्वयोः अपि अर्थः विशेषः इति कृत्वा अनयोः विशेषयोः मिथः अभेदान्वयः भवितुं नार्हति। भेदेन एव अन्वयः भवति। अनुप्रयोगस्तु तेषामेव येषाम् अभेदेन अन्वयः वर्तते। कृभुः अस् येन केन सह अपि धातुना सह सामान्यत्वेन अभेदं कल्पयन्ति एते त्रयः धातवः। सम्पद् इति धातुस्तु विरुद्धार्थः वर्तते, नाम एधधातोः एव अर्थम् अनुसरति इति नास्ति। एवं खलु। इति सिद्धान्तपूर्वकम् अस्माभिः तत्र पठितम्। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयश्च अस्माभिः इत्थं पठिताः। एवञ्च क्रीप्रत्याहारे सम्पदोऽपि कुतो न ग्रहणमित्यत आह सम्पदि स्थिति अनन्वितार्थत्वादिति। अग्रे उक्तं सिद्धस्य वस्तुनः रूपान्तरापत्तिः सम्पदेरर्थः एधादिधातोस्तु आं प्रकृतिभूतस्य वृद्ध्यादिः इत्यर्थः। तयोः उभयोः अपि विशेषरूपत्वेन सामान्यविशेषभावाभावेन अभेदान्वय असम्भवादित्यर्थः। इति एतावान् विषयः अस्माभिः विस्तरेण तत्र व्याख्यायाः अपि सरलीकरणं विधाय गतपाठे ज्ञातः। अधुना तावत् तत्र अग्रे अस्माभिः पठनीयं वर्तते। एवञ्च अस्माकं क्रमे भुवादिप्रकरणस्यास्य तत्र 37 पाठः आरब्धो भवति। एवं किल। तत्र अग्रे कथयति अतएव कृभ्वस्तीनां ग्रहणम् इति भाष्यं सङ्गच्छते इति भावः। एवं खलु। कृभु अस् इत्येतेषां ग्रहणं भवति, नाम प्रत्याहारे अपि कृभु अस् एते ये त्रयः धातवः वर्तन्ते तेषामेव ग्रहणमत्र कर्तव्यम्। अन्यः धातुः तत्र नानुमतः। एवं खलु। आम्, प्रत्याहारकल्पना च या वर्तते सापि भाष्यादेव उद्भूता वा इति एतदर्थं तु भाष्यमपि एकवारम् अस्माभिः द्रष्टव्यम्। तत्र काशिकां यदि पश्यामः तत्र तु प्रत्याहारचर्चा अस्ति। तत्र उक्तं क्रियति प्रत्याहारेण गृभस्थयः गृह्यन्ते इति। तर्हि नूनमेव भाष्यादेव इदं एतादृशः सिद्धान्तः उद्धृतः अस्ति। यतोहि दीक्षितेन इदं प्रथमतया इदमुच्यते इति नास्ति। इतः पूर्वं काशिका कृता एव वस्तुतः भाष्यकारानन्तरम् अत्र अस्मिन् विषये अस्माकं कृते सरलीकृत्य विषयः उपस्थापितः। तदुत्तरवर्तिभिः दीक्षितादिभिः स एव पन्थाः अत्र अनुसृतः वर्तते। व्याख्यात्रा भाष्यस्य प्रामाण्यं प्रदाय पुष्टिः अपि अस्य विचारस्य क्रियमाणा वर्तते। नाम सम्पद्धातुः अत्र नैव गृह्यते, परन्तु प्रकृते कृ भू अस् एते त्रयः ये सन्ति धातवः एतेषामेव प्रकृते
ग्रहणं भवति इति भाष्यमपि इह प्रमाणं भवति इति भावः। सम्यक् अग्रे उच्यते। ननु आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रं खलु अग्रे पठिष्यते। कथयति इति क्रियः आत्मनेपदविधायकसूत्रं वक्ष्यमाणं व्यर्थम्। एवं खलु आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इत्यनेन किं क्रियमाणं वर्तते? कः तस्य अर्थः दृष्टः? आम् प्रवृत्त्या तुल्यम् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं स्यात् इत्युच्यते। एवं खलु तर्हि तत्र आक्षिप्यते किं नाम आम् प्रत्ययवत् इति क्रियः आत्मनेपदविधायकं सूत्रं वक्ष्यमाणं व्यर्थं। कुतः? किं कारणं? किमर्थं व्यर्थं तद् वदति? क्रियः किंसंज्ञकं पदम् अग्रे भवेत्, किंसंज्ञकः लादेशः अग्रे भवेत्, परस्मैपदसंज्ञको वा आत्मनेपदसंज्ञको वा लादेशः अग्रे भवेत् इत्येतस्मिन् विषये कः वदिष्यति भोः? अतः सूत्रमेव इदं व्यर्थम् इति कथं भवता उच्यते? एवं खलु। परन्तु तस्यापि युक्तिः अस्ति। कथयति स्वरितञ्यतः इत्येव तत्सिद्धेः वा न वा? स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इति खलु उच्यते। स्वरिते तु यः धातुः ञिच्च यः धातुः तस्मात् अथवा तादृशात् धातोः तत्र कर्तृगामिनि क्रियाफले सति आत्मनेपदत्वं भवति, अन्यथा परस्मैपदत्वं नाम परस्मैपदसंज्ञकः प्रत्ययः भवति इत्युच्यते। तर्हि प्रकृते आत्मनेपदसंज्ञकः प्रत्ययः अपेक्षितः खलु? एवं खलु आत्मनेपदसंज्ञकः प्रत्ययः अपेक्षितः। सः तु स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इति यत् सूत्रं पूर्वं पठितं तेन एव सूत्रेण सिद्धः भवति। नाम आत्मनेपदसंज्ञकाः प्रत्ययाः तेन एव खलु सिद्धाः भवन्ति। एवं खलु इत्याशङ्क्याः नाम एतादृशीम् आशङ्कां कुर्वन् कथयति कः ग्रन्थकारः? नाम आशङ्कापि बोधाय एव, परन्तु तथा विषयस्य उपस्थापनं व्याख्यातॄणां ग्रन्थकर्तॄणां च तत्र शैली काचित् भवति। नाम एवं रीत्या विषयस्य उपस्थापनस्य करणस्य। अस्तु उच्यते क्रियस्त्विति मूले पश्यन्तु। क्रियस्तु कर्तृगामिनी क्रिया क्रियस्तु क्रियाफले परगामिनी परस्मैपदे प्राप्ते। एवं खलु नाम यः धातुः नाम एतेषु त्रिषु धातुषु नाम येषाम् अनुप्रयोगः क्रियते तेषः डुक्रिं करणे इति योऽयं धातुः वर्तते सः ञित् वर्तते इति कृत्वा आत्मगामी नाम कर्तृगामी यदा फलं भवति तदा आत्मनेपदं, परगामी यदा क्रियायाः फलं भवति तदा परस्मैपदत्वं भवति इति खलु उच्यते। तत्रैव शङ्क्यते। किं शङ्क्यते? तदेव नाम तत्र क्रियस्तु क्रियाफले परगामिनी परस्मैपदे प्राप्ते इति। नाम क्रियधातुः यः वर्तते तस्मात् आत्मने नाम स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इत्यनेन आत्मनेपदप्रत्ययः क्रियधातोः नाम आमन्ताद् यः अनुप्रयुक्तः क्रियधातुः तस्मात् लिटः स्थाने आत्मनेपदसंज्ञकः प्रत्ययः न भवितुमर्हति इति न भवति। निश्चयेन भवितुमर्हत्येव। केन? स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इत्यनेन। परन्तु कर्तृगामी क्रियाफलं यदा भवति तदैव खलु परगामी यदा क्रियाफलं तदा परस्मैपदत्वम् अपि लभ्यते किल? तद् अत्र नापेक्षितम्, अनुप्रयोगसन्दर्भे नापेक्षितम्।
एवं किल। एवं तर्हि प्रकृते अपेक्षा का अस्ति? प्रकृते अपेक्षा एषा वर्तते यत् तत्र परगामी क्रियाफलं वा भवतु, आत्मगामी वा फलं वा भवतु, आत्मनेपदसंज्ञकः प्रत्ययः एव अपेक्षितः। एवं खलु। एधाञ्चकार इति रूपं नापेक्षितम्। एधाञ्चक्रे, क्रियाफलम् आत्मगामी वा भवतु परगामी वा भवतु, एधाञ्चक्रे इत्येव तत्र प्रयोगः भवति। एवं किल। अतः तत्र नाम तदर्थं प्रकृते आम् प्रत्ययपदक्रियोनुप्रयोगस्य इति सूत्रं व्यर्थम् अस्ति इति वक्तुं न शक्यते भोः इत्यस्ति विषयः। एवं खलु। तर्हि अयं सिद्धान्तः ज्ञातः। अपि च एका स्पष्टता अत्र इतोपि कर्तव्या। एषा स्पष्टता अग्रिमविचाराणाम् अवगमनाय अथवा अग्रिमसूत्रस्य पठनात् पूर्वमेव, यद्यपि सा व्यवस्था पठिता वर्तते, परन्तु ताद्व्यवस्थासम्बन्धीनी स्पष्टता अत्र बुद्धौ स्थापनीया। अनुदात्तङ्गित आत्मनेपदमित्यनेन सूत्रेण यः धातुः अनुदात्तेत भवति ङिच्च भवति, तस्मात् कीदृशः प्रत्ययः विधीयते? आत्मनेपदसंज्ञकः प्रत्ययः विधीयते। एवं खलु। तत्र एषा चर्चा नास्ति का यत् आत्मगामी क्रियाफलं वा भवतु परगामी वा क्रियाफलं भवतु तदा आत्मनेपदसंज्ञकः प्रत्ययः न। तत्र क्रियाफलस्य आत्मगामित्वं वा परगामित्वं वा इति न चर्चितं। न चर्चितं तर्हि क्रियाफलम् आत्मगामित्वं वा भवतु, क्रियाफलस्य आत्मगामित्वं वा भवतु परगामित्वं वा भवतु, आत्मनेपदसंज्ञकः प्रत्ययः एव भवति। अनुदात्तेत यः धातुः ङिच्च यः धातुः, तस्मात्। विषयः स्पष्टः। उदाहरणाय एधते इति अस्ति, बाधते इति वा अस्ति। आत्मगामी क्रियाफलं वा भवतु परगामी क्रियाफलं वा भवतु, आत्मनेपदसंज्ञकः प्रत्ययः एव भविष्यति। आम्, आत्मनेपदसंज्ञकः प्रत्ययः एव एभ्यः धातुभ्यः भविष्यति यदि क्रियाफलं कर्तृगामी अस्ति, अर्थात् आत्मगामी अस्ति। इति केषां धातूनां विषये? ये स्वरितेतः वर्तन्ते, ङितश्च वर्तन्ते, तेभ्यः। स्वरितेतां ङिताञ्च धातूनां क्रियाफलं नाम तेभ्यः या क्रिया ज्ञाप्यते, सा क्रिया, तस्याः यत् फलं तद् परगामी यदि भवति तदा परस्मैपदत्वं भवति। कुतः? आत्मगामित्वे सत्येव आत्मनेपदविधानस्य विशेषतया परिगणनत्वात्। एवं खलु। एवं तर्हि यदा फलस्य आत्मगामित्वं तदा आत्मनेपदं, परन्तु केभ्यः धातुभ्यः? स्वरितेभ्यः ङिद्भ्यश्च। परगामित्वं तदा परस्मैपदत्वं केभ्यः? स्वरितेभ्यः ङिद्भ्यश्च। अनुदात्तङ्गित आत्मनेपदम् इत्यत्र तु नास्ति। अत्र तु अनुदात्तेत् ङिच्च यः धातुः, तस्मात् आत्मनेपदसंज्ञकः प्रत्ययः एव भवति। क्रियाफलं परगामित्वं वा भजेत, आत्मगामित्वं वा भजेत, अर्थात् कर्तृगामित्वं वा भजेत। एवं खलु। किञ्च ये तु न सन्ति अनुदात्तेतः, ये च न सन्ति ङितः, ये च न सन्ति स्वरितेतः, ये च न सन्ति ङितः, तेभ्यस्तु केवलः परस्मैपदसंज्ञकः प्रत्ययः एव। तत्रापि किं नाम येभ्यः परस्मैपदसंज्ञकः एव प्रत्ययः भवति, सः अपि
क्रियाफलम् आत्मगामित्वं क्रियाफलम् आत्मगामी स्याद्वा परगामी स्याद्वा परस्मैपदत्वमेव सर्वदा। एवं खलु। अतः स्वरितञ्यतः कर्तृभिप्राये क्रियाफले अनुदात्तं यदा आत्मनेपदम् अथवा अनुदात्तं यदा आत्मनेपदं स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इति सूत्रद्वयविषये एषापि सूक्ष्मबुद्धिः नितान्तं कर्तव्या, अन्यथा आजीवनं भ्रमः भवति। कः? भोः, अत्र आत्मगामित्वम् अस्ति तथापि परस्मैपदत्वं श्रूयते, अत्र परगामित्वम् अस्ति तथापि आत्मनेपदत्वं स्वीक्रियते, नावगम्यते इति चेत् एतत् सूत्रद्वये एव सम्पूर्णतया समाधानं वर्तते। न, इतः आत्मनेपदप्रपञ्चनं तु अन्यदपि वर्तते, परन्तु धातूनां विषये सामान्यतया एषः विषयः अस्माभिः आद्यस्तरे बुद्धौ स्थापनीयः। यद्यपि आत्मनेपदप्रकरणमेव अग्रे वर्तते, परस्मैपदप्रकरणमेव अग्रे वर्तते, अर्थविशेषे कदाचित् क्वचित् आत्मनेपदत्वं भवति, क्वचित् परस्मैपदत्वं भवति, क्वचित् अर्थभेदाः भवन्ति, क्वचित् उपसर्गयोगे आत्मनेपदत्वं भवति। तत्सर्वम् अग्रे पठिष्यते, परन्तु सद्यः इदं नूनम् अपेक्षितं यावद्विवरणम् अधुना मया कृतं। यद्यपि इदं पठितमेव, तथापि इदानीम् इतः अग्रे सः विषयः यदि स्पष्टः अस्ति, अनुदात्तं आत्मनेपदं स्वरितञ्यतः कर्तृभिप्राये क्रियाफले, तर्हि अत्रत्यस्य विषयस्य अवगमनायापि महान् कालः अपेक्षितः इति न भविष्यति। एवं किल? एवं तर्हि तत्र अग्रे उच्यते, सूत्रमुच्यते, तदेव उक्तं खलु, क्रियस्तु क्रियाफले परगामिनि परस्मैपदे प्राप्ते। कुतः? स्वरितञ्यतः कर्तृभिप्राये क्रियाफले, तद् लिटि नापेक्षितं। लिटि अपि सर्वात्मना तत्र क्रियः नाम क्रिञ् इति धातोः आत्मनेपदसंज्ञकः प्रत्ययः एव अपेक्षितः। तदर्थम् अग्रे अधुना सूत्रमत्र वर्तते आरभ्यमाणं। सम्यक्। तच्च सूत्रं वर्तते एवं। यद्यपि अस्य सूत्रस्य सामान्येन अर्थः अस्माभिः क्रियप्रत्याहारस्य सिद्ध्यर्थं, नाम क्रिय इत्यत्र अनुप्रयोगः अन्यस्यापि अस्ति इति ज्ञातुं, नाम यः सिद्धान्तः तत्र उक्तः तस्य सिद्धान्तस्य स्पष्टीकरणाय सामान्येन अस्य सूत्रस्य अर्थः पूर्वं विचारितः वर्तते। तथापि विशेषतया इदं सूत्रम् अधुना अस्माभिः अत्र पठ्यते। तत्र सूत्रं वर्तते, आम् प्रत्ययवत् क्रियोऽनुप्रयोगस्य इत्यस्ति। सूत्रमिदं प्रथमाध्यायस्य तृतीयपादस्य 63तमं सूत्रं वर्तते। सम्यक्। पूर्वं यावद्वा एतत् सूत्रविषये अस्माभिः अवगतं, नाम क्रीं प्रत्याहारसाधनवेलायां, तावत् वयं बुद्धौ स्थापयामः। अधुना तावत् अस्य सूत्रस्य एकैकमपि सोपानं सम्मुखी कुर्वन्तः वयं सर्वमपि विशेषं पठिष्यामः। अस्तु, सूत्रे प्रथमं पदं भवति आम् प्रत्ययवत् इत्यस्य विग्रहः वक्ष्यते, मूले एव वक्ष्यते। आम् प्रत्ययवत् इति प्रथमं पदं भवति। इदम् अव्ययपदं भवति, वतिप्रत्ययान्तं भवति। वतिप्रत्ययान्ताः ये केऽपि शब्दाः दृश्यन्ते, अथवा यानि कानि अपि शब्दस्वरूपाणि दृश्यन्ते, तानि अव्ययानि भवन्ति। तच्च अस्माभिः तेन तुल्यं क्रिया चेद्वतिः इत्यादि सूत्रपठनवेलायां किञ्च अव्ययप्रकरणे अस्माकं तद्विषये ज्ञानमस्ति, अस्माभिः तत् पठितम् अस्त्येव। सम्यक्।
क्रियः द्वितीयं पदं किं वर्तते? क्रियः। क्रियः इति षष्ठ्यन्तं वर्तते, नाम षष्ठीविभक्तेः एकवचनान्तं वर्तते। तृतीयं पदं भवति अनुप्रयोगस्य इति। अनुप्रयोगस्य इत्यपि तत्र षष्ठीविभक्तेः एकवचनान्तं रूपं भवति। षष्ठीविभक्तेः एकवचनम् अत्र भवति। एवं खलु? आहत्य प्रकृते त्रीणि पदानि भवन्ति सूत्रे अस्मिन्। आम् प्रत्ययवत् क्रियः अनुप्रयोगस्य इति। एवं खलु? तत्र प्रकृतसूत्रं प्रति किं किम् अनुवर्तते इति द्रष्टव्यं। व्याख्याता कथयति अनुदात्तं यत आत्मनेपदम् इत्यतः आत्मनेपदमित्यनुवर्तते। समीचीनम्। अग्रे च उच्यते तत्रां प्रत्ययवत्, नैव किं कथयति, तत्र आम् प्रत्ययस्य आत्मनेपदाभावात् आह इति। अग्रे भिन्नः विषयः आरब्धः। तत्तु अनुदात्तं यत आत्मनेपदम् इत्यतः आत्मनेपदम् इत्यस्य अनुवर्तनं भवति। किञ्च इतः पूर्वं सूत्रक्रमे तत्र पूर्ववत्सनः इत्यपि एकं सूत्रं पठितं वर्तते। तस्मात् सूत्रात् पूर्ववत् इत्यपि अनुवर्तते। पूर्ववत् इत्यस्याः अनुवृत्तेः चर्चा अथवा अनुवृत्त्या लब्धस्य अस्य पदस्य विषये चर्चा व्याख्यात्रा अग्रे करिष्यते। समीचीनम्। सद्यः तावत् वयं तत्र अनुदात्तं यत आत्मनेपदम् इत्यतः आत्मनेपदम् इत्यस्य अनुवर्तनं भवति इत्येतावन्तं भागम् अथवा इत्येतावन्तं विषयम् एव बुद्धौ संस्थाप्य अग्रे पठामः। इदानीं सूत्रार्थः कर्तव्यः अस्ति, करिष्यते च। पूर्वमपि अस्माभिः सामान्येन सूत्रार्थः वयं श्रुतः। तथापि सूत्रार्थकरणाय प्रकृते सूत्रे यदि कस्मिंश्चित् पदे कस्यचित् विग्रहस्य सम्भावना अस्ति तर्हि तस्य पदस्य तत्र विग्रहः अस्माभिः आदौ कर्तव्यः भवति इति वयं सर्वत्र जानीमः। समस्तपदं वा भवतु, कृदन्तं वा भवतु, तद्धितान्तं वा भवतु, एवं किल। सद्यः अत्र आम् प्रत्ययवत् इति समस्तपदं वर्तते। किञ्च नाम अस्य तद्धितान्तत्वमपि वर्तते, नाम त्वप्रत्ययः अत्र प्रयुक्तः वर्तते इति भावः। समीचीनम्। अतः स्वयम् अस्य पदस्य व्याख्यानं, कस्य आम् प्रत्ययवत् इत्येतस्य पदस्य व्याख्यानं स्वयं ग्रन्थे कुर्वन् अस्ति तत्र मूलकारः। व्याख्याता तत्र इतोपि सरलीकृत्य अस्माकं कृते अर्थं बोधयिष्यति। एवं खलु? कथयति व्याख्यात्रा उक्तं तत्र आम् प्रत्ययस्य आत्मनेपदत्वाभावात् आह नाम कथयति, नाम आम् प्रत्ययः यः तत्र श्रुतः अस्माभिः तस्य तु आत्मनेपदत्वं नास्ति। तर्हि आम् प्रत्ययवत् क्रियानुप्रयोगस्य नाम आम् प्रत्ययः यथा वर्तते तद्वत् क्रियः अनुप्रयुक्तस्य क्रियः आत्मनेपदं तत्र भवति इति वक्तुं न शक्यते। कुतः? यतोहि आम् यः वर्तते तस्य आत्मनेपदत्वं नास्ति। आम् इति प्रत्ययस्य आत्मनेपदसंज्ञा न भवति। तर्हि आम् प्रत्ययवत् इत्यनेन किं विवक्षितं वर्तते तद् खलु ज्ञेयम्। तस्मिन् विषये अस्माभिः अधुना ज्ञातव्यं वर्तते। यतोहि तेनैव प्रकृते सूत्रार्थः स्पष्टतां यास्यति।
सम्यक् कथयति। आम् प्रत्ययो यस्मादिति अतद्गुणसंविज्ञानो बहुव्रीहिः इति। पूर्वम् असकृत् बहुषु प्रकरणेषु तद्गुणसंविज्ञानबहुव्रीहिः इत्येतस्मिन् विषये अतद्गुणसंविज्ञानो बहुव्रीहिः इत्येतस्मिन् विषये वा अस्माभिः पुनः पुनः चर्चा कृता वर्तते। सर्वादीनि सर्वनामानि इत्यत्र तु सम्यक्तया ज्ञातम् अस्माभिः। तदनन्तरं जक्षित्यादयः षट् इत्यत्र विग्रहः यदा जक्षित्यादयः इत्यस्य कृतः अथवा इत्यादयः इत्यस्य यदा विग्रहः कृतः तदा अपि अस्माभिः तद्गुणसंविज्ञानो बहुव्रीहिः अतद्गुणसंविज्ञानो बहुव्रीहिः इत्येतद् विषयद्वये विस्तरेण तत्र ज्ञातम्। एवं खलु। अपि च प्रकृतिसूत्रार्थः सम्यक्तया स्फुटतया ज्ञेयः इति यदि अस्ति तर्हि तद्गुणसंविज्ञानो बहुव्रीहिः अतद्गुणसंविज्ञानो बहुव्रीहिः इत्येतस्य विग्रहद्वयस्य विषये नाम बहुव्रीहेः तत्र प्रकारद्वयं यद् उच्यते तत् प्रकारद्वयस्य विग्रहः अथवा अर्थः अस्माभिः नूनमेव भवति ज्ञातव्यः। यद्यपि अयं विषयः पूर्वमपि उक्तः वर्तते तथापि प्रकृते प्रकरणानुरोधेन व्याख्यात्रा पुनः उच्यमानं वर्तते। कथं सः नाम अतद्गुणसंविज्ञानः बहुव्रीहिः कः भवति इति कथयन् अस्ति। पश्यामः। कथयति अग्रे व्याख्याता। तस्य अन्यपदार्थस्य गुणाः विशेषणानि नाम तद्गुणसंविज्ञानः इत्यस्य विग्रहः उच्यमानः अस्ति एषः। तत्र न तद्गुणसंविज्ञानः इत्यस्य तु स्वयमेव विग्रहः ज्ञातो भविष्यति। नाम अतद्गुणसंविज्ञानः इत्यस्य तु विग्रहः सरलः, परन्तु तद्गुणसंविज्ञानः इत्यस्य विग्रहः ज्ञायते यदि तर्हि अतद्गुणसंविज्ञानः इत्यस्यापि विग्रहः ज्ञातः भवति। परन्तु प्रकृते मूले अतद्गुणसंविज्ञानः इति उक्तं वर्तते। अतः तथैव नाम निषेधसहितस्य अतद्गुणसंविज्ञानं संविज्ञानः इत्यस्य विग्रहः उच्यमानः अस्ति व्याख्यात्रा अत्र। कथञ्चिदपि अवगन्तुं शक्यते। नयः एव भेदः खलु। तद्गुणसंविज्ञानः अतद्गुणसंविज्ञानः इत्यनयोः द्वयोः। प्रकृते अतद्गुणसंविज्ञानः इत्युक्तं वर्तते। किञ्च इदमपि स्मरन्तु, अतद्गुणसंविज्ञानः इति बहुव्रीहिः इत्यस्य विशेषणं वर्तते। अतद्गुणसंविज्ञानः इत्यत्रापि बहुव्रीहिसमासः भवति। नाम आदौ बहुव्रीहिः तथा नञ्तत्पुरुषः अपि वक्तुं शक्यः। अथवा नञ्तत् बहुव्रीहिः गर्भनञ्तत्पुरुषः इत्यपि वक्तुं शक्यः। ज्ञास्यते। पश्यन्तु। तस्य अन्यपदार्थस्य गुणशब्दः अस्ति खलु अग्रिमः तद्गुणसंविज्ञान इति समस्तपदे। तर्हि तत्र प्रथमः शब्दः कः? तच्छब्दः। तस्य नाम अन्यपदार्थस्य गुणाः अर्थात् विशेषणानि अथवा वर्तिपदार्थरूपाणि तेषां संविज्ञानम् एवं खलु। तस्य गुणानां संविज्ञानं तद्गुणसंविज्ञानं न तद्गुणसंविज्ञानम् अतद्गुणसंविज्ञानम् इति सरलं खलु। परन्तु तेषां नाम केषां? नैव। तस्य गुणानां संविज्ञानं तद्गुणसंविज्ञानं। तर्हि तत्र तस्य नाम कस्य, गुणाः नाम के, संविज्ञानं नाम किम्? एतत्त्रयं ज्ञातं चेत् तद्गुणसंविज्ञानम् इत्यस्य अर्थः अपि स्पष्टः भवति। तत्र कथयति तस्य अर्थात् अन्यपदार्थस्य गुणाः अर्थात् विशेषणानि अथवा वर्तिपदार्थरूपाणि एवं खलु तेषां संविज्ञानं। संविज्ञानं नाम क्रियान्वयितया ज्ञानं न विद्यते यस्य बहुव्रीहेः सः अतद्गुणसंविज्ञानः इत्युच्यते।
इदम् उदाहृत्य दर्शयति। यथा चित्रगुम् आनय इति। चित्रगुम् इति अस्ति तत्र। चित्राः गावः यस्य सः चित्रगुः। तत्र अस्माभिः बहुव्रीहिसमासप्रकरणे इदम् उदाहरणं पठितम् इति भवन्तः स्मरेयुः। एवं किल। तर्हि तत्र कथयति अत्र हि पुरुषस्य एव अन्यपदार्थस्य क्रियान्वयः। एवं खलु। न तु चित्राणां गवाम् अपि। तर्हि चित्राः गावः ये वर्तन्ते ते अत्र वर्तिपदार्थरूपाणि वर्तन्ते। वर्तिपदार्थरूपाणि नाम यानि पदानि अत्र समासं प्राप्नुवन्ति इति भावः। एवं खलु। तर्हि चित्रगुम् आनयनक्रिया प्रकृते वर्तते, तदेव कथयति अत्र हि पुरुषस्य एव अन्यपदार्थस्य, नाम पुरुषः यः अन्यपदार्थभूतः वर्तते तस्य क्रियान्वयः वर्तते, यः चित्रगुः वर्तते। चित्राणां गवां तु अत्र क्रियान्वयः नास्ति। सम्यक्। इदं नाम चित्रगुः इत्यत्र अस्माभिः सरलतादृष्ट्या यः विग्रहः अधुना उक्तः तत्र समन्वयनं कर्तुं शक्यते। एवं खलु। तस्य नाम अन्यपदार्थस्य, नाम कश्चन पुरुषः अन्यपदार्थभूतः यस्य कृते चित्रगुः इति शब्दः प्रयुज्यमानः वर्तते। अन्यपदार्थस्य गुणाः अर्थात् विशेषणानि वर्तिपदार्थरूपाणि। विशेषणानि नाम वर्तिपदार्थरूपाणि। तानि कानि? चित्राः गावः ययोः मध्ये समासः जायमानः अस्ति। सम्यक्। तेषां संविज्ञानं पदार्थद्वयमेव तत्र वर्तते, चित्र अपि च गो, अर्थात् चित्रा गावः इति। संविज्ञानं नाम क्रियान्वयितया ज्ञानं न विद्यते यस्य बहुव्रीहेः। एवं खलु। तादृशः अयं बहुव्रीहिः अतद्गुणसंविज्ञानः बहुव्रीहिः वर्तते। सर्वादीनि सर्वनामानि इत्यत्र तु तद्गुणसंविज्ञानः बहुव्रीहिः वर्तते। यतोहि तत्र अन्यपदार्थस्य गुणाः नाम वर्तिपदार्थरूपाणि तेषां क्रियान्वयितया ज्ञानं विद्यते। पदार्थेषु तत्र सर्वशब्दोऽपि वर्तते, सः तस्यापि ज्ञानं क्रियान्वयितया बहुव्रीहेः भवति तत्रापि। अतः तत्र सर्वशब्दः अपि सर्वादिगणे परिगणितः भवति इति तत्र पठितं खलु। एवमेव नाम तस्य विपरीतम् अस्ति अत्र, वा न वा इत्यस्ति। अग्रे कथयति तथा च प्रकृते नाम क्व? अत्रैव आं प्रत्ययवत् कथयति। आं प्रत्यये विनिर्मुक्तः आं प्रत्यये प्रकृतिभूतः एधादिधातुरेव आं प्रत्ययशब्देन लभ्यते इति भावः इति। एवं खलु। नाम कथम् अत्र विग्रहः कथम्? आं प्रत्ययः यस्मात्। एवं खलु। आम् इति प्रत्ययः यस्मात्, सः आं प्रत्ययः। सः कः? एधधातुः अत्र आं प्रत्ययः वर्तते। एवं खलु। अपि च तदेव आं किमुक्तं? तथा च प्रकृते आं प्रत्यये विनिर्मुक्तः नाम आं प्रत्ययात् भिन्नः, तस्मात् मुक्तः, तस्मात् विनिर्मुक्तः यः वर्तते केवलः एधधातुः। यः एधधातुः आं प्रत्ययस्य कृते प्रकृतिरूपः वर्तते। एवं खलु। कथयति आं प्रत्ययप्रकृतिभूतः, आं प्रत्ययस्य प्रकृतिरूपः एधादिधातुरेव आं प्रत्ययशब्देन लभ्यते। आं प्रत्यय इत्यनेन एधादिधातुरेव लभ्यते। कुतः? अतद्गुणसंविज्ञानो बहुव्रीहिः वर्तते। यदि तद्गुणसंविज्ञानः बहुव्रीहिः स्यात् तर्हि एधधातुना सह आम् अपि बुध्येत, परन्तु तथा नास्ति। सम्यक्।
कथयति आम् प्रत्ययशब्देन लभ्यते इति भावः। नाम एवं रीत्या अत्र अस्माभिः अवगन्तव्यम् इति। अग्रे कथयति आम् प्रत्ययवदिति तृतीयान्ताद्वतिः। एवं खलु तत्र आम् प्रत्ययेन तुल्यम् इत्येतस्मिन् अर्थे वतिप्रत्ययः भवति। एवं किल तेन तुल्यं क्रिया चेद्वतिः इत्यादि विधानं पूर्वं पठितं खलु। तत्र तस्यैव वतिप्रत्ययविषये अस्माभिः पठितम्। अतः तत्र वतिप्रत्ययान्तः अयं शब्दः अथवा इदं पदं वतिप्रत्ययान्तम् अव्ययत्वं भजते। तच्च पूर्वम् अस्माभिः पठितं वर्तते। तर्हि आम् प्रत्ययः कः? एधधातुः वर्तते। तद् एधधातुवत् आम् प्रत्ययवत् इति अर्थः लभ्यते तावता। तर्हि अनुप्रयुज्यते इति अनुप्रयोगः। एवं किल नाम आम् प्रत्ययवत् क्रियः अनुप्रयोगः। अनुप्रयोगः इत्यत्र कथं विग्रहः वक्तव्यः तदस्ति उच्यमानम्। अनुप्रयुज्यते इति अनुप्रयोगः। ततः उच्यते कर्मणि घञ्। नाम अत्र घञ् प्रत्ययः वर्तते, स च कर्मार्थे वर्तते। अनु उपसर्गपूर्वक अनुप्र इति उपसर्गद्वयपूर्वक युजधातोः घञ् सति अनुप्रयुज्य उपधागुणः चोकोः गण्यतोः इत्यनेन चकारस्य कुत्वं गकारः आगच्छति, अनुप्रयोगः इति रूपं सिद्धं भवति। कथयति पञ्चम्यर्थे षष्ठी। अनुप्रयोगस्य इत्यत्र षष्ठी अस्ति, परन्तु सा षष्ठी पञ्चम्याः अर्थे विहिता अस्ति। एवं किल पञ्चम्याः यः अर्थः भवति तस्मिन् अर्थे एषा षष्ठी विहिता वर्तते। इदमपि व्यत्ययेन न सत्यं। नाम व्यत्ययव्यवस्था अस्माभिः गतप्रकरणेषु तत्र तत्र प्रयोजनानुसारम् अथवा आवश्यकतानुरोधेन श्रुता वर्तते। पठिष्यते तु अग्रे इति उक्तमेव। सम्यक्। नाम तदेव अनुप्रयुक्तात् इति अर्थः अत्र अनुप्रयोगात् इति अर्थः अत्र लब्धः भविष्यति। तदाह आम् प्रकृत्या इत्यादिना तत्र सूत्रार्थः द्रष्टव्यः। पश्यन्तु सूत्रार्थम् आम् प्रकृत्या तुल्यम्। आम् प्रकृतिः आमः प्रकृतिः आम् प्रकृतिः एवं विग्रहः। सम्यक्। आमः प्रकृतिः प्रकृते कः वर्तते? एधधातुः वर्तते। आम् प्रकृत्या तुल्यम् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं स्यात्। एवं खलु इत्यस्ति। सम्यक्। तर्हि स्पष्टं खलु। आम् इति प्रकृतिः यस्य धातोः वर्तते, यथा उदाहरणाय प्रकृते एध इति धातुः प्रकृतिः वर्तते। कस्य? आम् इति प्रत्ययस्य। एवं किल तस्य अनुप्रयोगः भवति। नाम तस्मात् यः प्रत्ययः यादृशः प्रत्ययः नाम प्रश्नेपदसंज्ञको वा आत्मनेपदसंज्ञको वा स एव प्रत्ययः अनुप्रयुक्तात् क्रियधातोः विहितस्य लिटः स्थाने अपि भविष्यति इति भावः। सम्यक्। अतः वयं प्रकृते लस्य स्थाने त इति आदेशम् अत्र करिष्यामः। यतोहि एधधातुः आत्मनेपदी धातुः वर्तते। अतः आत्मनेपदसंज्ञकः प्रत्ययः आत्मनेपदसंज्ञकः लादेशः एव लिटः स्थाने प्रकृते भविष्यति। करिष्यामः वयं त इति भविष्यति लिटः स्थाने इति भावः। एवं खलु
इति एतावत् पर्यन्तं सामान्येन सूत्रार्थः अवगतः। आं प्रकृत्या आमः प्रकृतिः आं प्रकृतिः तया आं प्रकृत्या तुल्यम् अनुप्रयुज्यमानात् क्रियः नाम अनुप्रयोगः क्रियते यस्य क्रिय इति धातोः आत्मनेपदं स्यात्। आत्मनेपदसंज्ञकः लादेशः भवति इति भावः। लस्य स्थाने परस्मैपदसंज्ञकाः वा आत्मनेपदसंज्ञकाः एते लस्य स्थाने भवन्ति इति वयं जानीमः। अतः सूत्रार्थस्य स्पष्टता अत्र विधेया। तथा सम्यक् कथयति अग्रे इतोपि सरलीकृत्य आं प्रकृतेः भवितुं योग्यम् इतोपि सरलीकृत्य सूत्रार्थं कथयति। अतः अत्रापि अधिकस्पष्टतार्थम् अवधानं कुर्वन्तु कृपया। किं कथयति? आं प्रकृतेः भवितुं योग्यं यदात्मनेपदं तद् अनुप्रयुज्यमानात् क्रियोऽपि स्यादिति यावत्। अनुप्रयुज्यमानः यः धातुः वर्तते क्रिञ् तस्मादपि भवतु, तस्मादपि तस्य विधानं भवतु इति। सम्यक् कथयति। अत्र न प्रत्याहारग्रहणं। तर्हि इतः पूर्वं यावद् विवरणम् अस्माभिः पठितं एतावता, तर्हि तत्र एधाम् इति यद् वर्तते तस्मात् कृ इति धातुः यः वर्तते तस्मात् आत्मनेपदसंज्ञकः प्रत्ययः भवति इति स्पष्टं। यतोहि एधधातुः आत्मनेपदसंज्ञकः एधधातुः आत्मनेपदी वर्तते। अतः सम्यक् अग्रे कथयति। अत्र न प्रत्याहारग्रहणं नाम प्रकृते आं प्रत्ययक्रियोऽनुप्रयोगस्य इत्यत्र क्रिय इत्यनेनापि क्रिञ्जानुप्रयुज्यते लिटि इत्यत्र यथा प्रत्याहारः आश्रितः तद्वत् अत्रापि प्रत्याहारः आश्रीयताम् इत्येतत् तथा नास्ति अत्र। कुतः कथयति? नाम प्रकृते क्रियधातोः एव ग्रहणं वर्तते। डुक्रियति एकस्य एव ग्रहणं वर्तते, प्रत्याहारस्तु अत्र नास्ति। कथयति? अनुप्रयोगस्य इत्येव सिद्धे क्रियग्रहणात् इह न प्रत्याहारग्रहणम् इति भाष्यं। तर्हि भाष्यस्य एतां पङ्क्तिं श्रुत्वा ज्ञायते यत् प्रकृते भाष्यस्य एव सर्वापि एषा योजना अस्ति, प्रत्याहारकल्पना। यद्यपि सूत्रकारस्य इदम् इष्टं, परन्तु सूत्रकारस्य अभिप्रायः अत्र वर्तते इति भाष्यादेव सर्वं लब्धं वर्तते। सम्यक् कथयति। अनुप्रयोगस्य इत्येव सिद्धे क्रियग्रहणादिह न प्रत्याहारग्रहणं, नाम प्रत्याहारग्रहणम् अत्र नास्ति इति भाष्ये उच्यते। अग्रे कथयति। परगामिन्यपि क्रियाफले क्रियधातोः आत्मनेपदार्थः अयम् आरम्भः इति। अवधानेन पश्यन्तु। परगामिनि क्रियाफले सत्यपि क्रियधातोः आत्मनेपदसंज्ञकः प्रत्ययः एव भवतु तदर्थम् अयम् आरम्भः कृतः वर्तते। कः? आं प्रत्ययवत्क्रियोऽनुप्रयोगस्य। आत्मगामिनि क्रियाफले वा परगामिनि क्रियाफले वा तत्र क्रियधातोः आत्मनेपदसंज्ञकः प्रत्ययः एव अपेक्षितः तदर्थम् आं प्रत्ययवत्क्रियोऽनुप्रयोगस्य इत्युच्यते। एवं किल? ततः कथयति। इन्दाञ्चकार इत्यादौ तु परगामिनि क्रियाफले न अनेन आत्मनेपदम् इति। एवं खलु? इन्दाञ्चकार तस्य किञ्चित् चर्चा गते पाठे क्वचित् सत्यं गते पाठे क्वचित् कृता। अस्य सूत्रस्य सरलतया अर्थकथनवेलायाम् इन्दाञ्चकार इति उक्तम्। इति परमैश्वर्ये इति धातुः भवति, इति त्वान्नं भवति, इन्द् इति लभ्यते। अयं धातुः परस्मैपदी वर्तते, नाम एध इति धातुवत् आत्मनेपदी नास्ति, परस्मैपदी वर्तते। अतः कथयति
इत्यादौ तु परगामिनी क्रियाफले न आत्मनेपदम्। अत्र तु परगामिनी क्रियाफलत्वं भवति, यतोहि परस्मैपदत्वं भवति धातोः। अतः आत्मनेपदत्वं न भवति, परन्तु परस्मैपदत्वमेव तिष्ठति इति भावः। अत्र सर्वात्मना परस्मैपदत्वमेव भवति। परगामी वा क्रियाफलं भवतु, आत्मगामी वा क्रियाफलं भवतु, अत्र आत्मनेपदत्वं तु न भवति। कुतः? यत् इन्दाम् एतस्मात् क्रियः अनुप्रयोगः कर्तव्यः, तर्हि अत्र विद्यमानः यः इन्दधातुः आम् प्रकृतिकः, सः धातुः आत्मनेपदी नास्ति। एध इति धातुवत् अयं परस्मैपदी वर्तते। सम्यक् कथयति। आम् प्रकृतेः इति परमैश्वर्ये इति धातोः आत्मनेपदाभावात्, नाम आत्मनेपदत्वं नास्ति इति कृत्वा तस्य परस्मैपदीत्वात्, नाम सः परस्मैपदी वर्तते धातुः। एवं खलु कथयति। एतदर्थमेव आम् प्रत्ययवत् इत्युपात्तम्। आम् प्रत्ययवत् इत्यस्य ग्रहणम् एतदर्थमेव कृतम्। अतः तत्र आम् प्रकृतिकः धातुः परिशीलनीयः। सः यदि आत्मनेपदसंज्ञकः, तर्हि क्रियः अपि आत्मनेपदसंज्ञकः प्रत्ययः भविष्यति। यदि सः आम् प्रकृतिकः धातुः परस्मैपदसंज्ञकः, तर्हि क्रियः अपि परस्मैपदसंज्ञकः प्रत्ययः एव भविष्यति इति अत्र बुद्धौ स्थापनीयम्। अस्मिन् विषये व्याख्यात्र नाम तत्र इतोपि अत्र सूत्रस्य अर्थः यः दृष्टः, तस्य विस्तरेण अवगमनार्थं मूले इतोपि किञ्चित् उच्यमानं वर्तते, तद् अपि अस्माभिः अत्र द्रष्टव्यमस्ति। कथयति। ननु इन्दाञ्चकार इत्यादौ मास्तु अनेन सूत्रेण परगामिनी क्रियाफले आत्मनेपदम्। एवं खलु। इन्दाञ्चकार इत्यत्र अनेन सूत्रेण, केन सूत्रेण? आम् प्रत्ययवदक्रियोनुप्रयोगस्य। यतोहि इतः गतपङ्क्तौ किमुक्तम्? एतदर्थमेव आम् प्रत्ययवदित्युपात्तम्। उपात्तं नाम गृहीतं, सूत्रे पठितम् इति वा अर्थः। नाम इन्दाञ्चकार इत्यादिषु आत्मनेपदं न भवेत्, परन्तु आम् प्रत्ययवदेव प्रत्ययः भवेत्। आम् प्रकृतिः, आम् प्रकृत्या तुल्यमेव तत्र नाम आम् प्रत्ययः यस्मात् धातोः विहितः, सः धातुः यत्पदी तत्पदसंज्ञकः एव प्रत्ययः। अनुप्रयुक्तात् क्रियधातोः अपि भवतु। इन्द् इति नाम तत्र इदि इति धातुः, सः परस्मैपदी चेत् क्रियधातोः परस्मैपदसंज्ञकः प्रत्ययः एव भवेत्। इन्दाञ्चकार इत्यादीनि रूपाणि सिद्धेयुः। इतरतः इन्दान् चक्रे, क्षन्तव्यम्, एधान् चक्रे इत्यत्र एधधातुः आत्मनेपदसंज्ञकः, अतः तत्र आत्मनेपदसंज्ञकः प्रत्ययः एव स्यात्। एवं खलु। ततः अग्रे कथयति। ननु इन्दाञ्चकार इत्यादौ मास्तु अनेन सूत्रेण परगामिनी क्रियाफले आत्मनेपदम् इति। अनेन सूत्रेण परगामिनी क्रियाफले आत्मनेपदविधानम् अनेन सूत्रेण मास्तु। वस्तुतः अनेन सूत्रेण प्राप्यमाणमपि नास्ति, परन्तु सूत्रार्थं यदा वयं पश्यन्तः स्मः, आम् प्रत्ययवत् तुल्यम् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं स्यात्। परन्तु आत्मनेपदत्वस्य उत्पत्त्यर्थम् आम् प्रकृतिकः यः धातुः वर्तते, तस्य आत्मनेपदत्वं खलु अपेक्षितं, तच्च अत्र नास्ति। अतः किं वक्तुम् इच्छति व्याख्याता इति अग्रिमं किञ्चित् विवरणं श्रुत्वैव ज्ञास्यते। कथयति। ननु इन्दाञ्चकार इत्यादौ पुनः पठन् अस्मि तामेव पङ्क्तिं। मास्तु अनेन सूत्रेण परगामिनी क्रियाफले आत्मनेपदम्। पूर्वमुक्तं नाम अनेन आत्मनेपदत्वं न भवति परगामिनी क्रियाफले, यतोहि इति परमैश्वर्ये इति यः धातुः वर्तते, तस्य आत्मनेपदत्वं नास्ति, परस्मैपदित्वम्। आत्मनेपदित्वं नास्ति, परस्मैपदित्वम् अस्ति। एवं खलु उच्यते। परगामिनी क्रियाफले आत्मनेपदं भवति। एवं सम्यक् कथयति। आत्मगामिनी तु क्रियाफले
स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इति आत्मनेपदं दुर्वारम्। एवं किल। इदानीं प्रकृते स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इत्यनेन आत्मनेपदं दुर्वारमिति यदुच्यमानं वर्तते, तदर्थमिदं ज्ञातव्यमत्र अपेक्षितं वर्तते। किम् इति परमेश्वर्ये इति धातुः स्वरितेत् अस्ति वा? ञित्तु नास्ति, स्वरितेत् अस्ति वा? तदर्थं किं कर्तव्यं? तदर्थम् एषः धातुः धातुपाठे स्वरितेत्वेन पठितः अस्ति वा न वा, अथवा कश्चन पक्षत्वेन एव विचारः स्थापितः वर्तते व्याख्यात्रा अत्र वा इत्यपि द्रष्टव्यं। न, धातुपाठं दृष्ट्वा ज्ञायते। अस्माभिः अग्रे चिरेण पठिष्यते अपि यत् अयं धातुः तत्र परस्मैपदी एव वर्तते। तत्कुतः इति चेत् अयं स्वरितेत् नास्ति, ञित् नास्ति, अनुदात्तेत् नास्ति, ङित् नास्ति। सम्यक्। सामान्यतया इदित् अस्ति तावदेव। तथापि अत्र नाम पूर्वपक्षत्वेन एषः सर्वोऽपि विचारः उच्यमानः वर्तते। गतपङ्क्तिः पठिता खलु, ननु इन्दाञ्चकार मास्तु अनेन परगामिक्रियाफले आत्मनेपदत्वम्। एवं खलु। तदनन्तरम् अवधानेन पश्यन्तु, आत्मगामिनी तु क्रियाफले स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इति आत्मनेपदं दुर्वारं। तेन तु अत्र आत्मनेपदं वारयितुं न शक्यते। परन्तु अयं पूर्वपक्षिणः मिथ्यादोषः इति भाति, अथवा एवमेव पक्षस्थापनं ब्राह्मणाय इति मम भाति। यतोहि अयं स्वरितेत् एव नास्ति खलु धातुः। कः? इति परमेश्वर्ये। आम्, परन्तु सत्यं, सम्यगेव उक्तम्। एषः कस्य विषये वदन्नस्ति? अनुपर्युक्तात् क्रियः धातोः विषये कथयन्नस्ति। यतोहि क्रियं धातुः ञित् अस्ति। तद् क्रियन्तात् नाम अनुपर्युक्तात् क्रियधातोः इदं सर्वमपि उच्यमानं वर्तते। आम्, अस्तु। कथयति, परगामिनी तु क्रियाफले स्वरितञ्यतः इति आत्मनेपदं दुर्वारं। सम्यगेव आक्षिप्यमाणं वर्तते पूर्वपक्षिणा। यतोहि केवल इन्द् धातोः विषये न, अनुपर्युक्तः यः क्रियाधातुः सः तु उभयपदी खलु ञित्वात्, स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इति इत्येतस्य च प्रवृत्त्या। सम्यक् कथयति, अस्य सूत्रस्य एधाञ्चक्रे इत्यादौ परगामिनी क्रियाफले आत्मनेपदस्य अप्राप्तस्य विधाने एव समर्थतया आत्मगामिनी क्रियाफले स्वरितञ्यतः इति प्राप्तस्य आत्मनेपदस्य निवारणे सामर्थ्याभावात्। एतत् अवधानेन अत्र अवगन्तव्यमस्ति। अयं सर्वोऽपि पूर्वपक्षः सम्यक् अवगन्तव्यः। ततः समाधानं यद् उक्तं वर्तते, नाम वस्तुतः अस्य सूत्रस्य अर्थविषये इतोपि यद् ज्ञातव्यम् अस्माभिः वर्तते, ग्रन्थकारेण च ज्ञापनीयं यद् वर्तते, तस्य कृते अस्य पठनम् अवगमनं नितान्तमपेक्षितं। पश्यन्तु किं कथयति, नाम स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इत्यनेन तु आत्मनेपदं वारयितुं न शक्यते इन्दान् कृ इत्येतस्मात्। यतोहि कृ धातुः आत्मनेपदी अपि परस्मैपदी अपि स्वरितञ्यतः इत्यादि नियमवशात्। कथयति, अस्य सूत्रस्य एधाञ्चक्रे इत्यादौ, एधाञ्चक्रे तत्र एधाम् इत्यत्र कृ धातुः आत्मनेपदसंज्ञकः प्रत्ययः एव भवतु इत्युक्तं खलु। परगामिनी क्रियाफले, नाम क्रियाफलं यदा परगामिनी भवति तदा आत्मनेपदस्य अप्राप्तस्य, नाम तदा आत्मनेपदं तत्र प्राप्तं न भवति इति कृत्वा विधाने एव समर्थतया, नाम परगामिनी क्रियाफले सत्यपि आत्मनेपदस्य एव विधानं भवतु इति सामर्थ्यमस्य तत्र भवति इति कृत्वा आत्मगामिनी क्रियाफले, नाम आत्मगामी यदा क्रियाफलं भवति तदा स्वरितञ्यतः इति प्राप्तस्य, नाम स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इत्यनेन प्राप्तस्य आत्मनेपदस्य निवारणे, आत्मनेपदस्य निवारणे सामर्थ्याभावात्, नाम सामर्थ्यस्य अभावः अस्ति। कस्य सूत्रस्य? आम् प्रत्ययपदक्रियोनुप्रयोगस्य। अतः इन्दाञ्चकार इत्यत्र आत्मनेपदमपि स्यात् इति आक्षेपः अस्ति एतावता विवरणेन। एतमाक्षेपं स्मरन्तः अग्रिमं च अत्र समाधानं प्रति वयं गमिष्यामः अग्रिमे पाठे। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते।
मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च बुहादिप्रकरणस्यास्य अस्माकं क्रमे तत्र 37 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।